ఓం శ్రీ గణేశాయనమ అడ్డంకులను అధిగమించడానికి అత్యంత శక్తివంతమైన ఉచ్ఛిష్ట గణపతి స్తోత్రం ఈ స్తోత్రం చదివిన వారికి ఎటువంటి కార్యం తలపెట్టినా విజయవంతం కాగలదు జ్ఞానాన్ని బుద్ధిని శక్తిని అందిస్తుంది మరియు శత్రుబాధలు రుణ బాధలు తొలగిపోతాయి కోరిన కోరిక నెరవేరుతుంది नमामि देवं सकला सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हरकिरीटजुष्टं चतुर्भुजं पाशवराभयानि शृणिं च हस्तं गणपं त्रिनेत्रं स चामरस्त्रियुगलेन युक्तम् षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनातकल्पम् रूपमनोज्ञं शरणं प्रपद्ये वेदान्तवीद्यं जयतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं नायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः दण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रम् शिवस्य मौलाववलोक्यचन्द्रं सुषुण्डया मुग्धतया स्वकीयम् भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतानः पितुर्झटाझूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तुकामः समहिद्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घै क्रीडन् कुमारं जितवा निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो स पायात् आगत्य योचैर्हरिना विपद्मम् ददर्शतत्ताशुकरिण तच्च उद्धर्तुमिच्छान् विधिवादवाक्यं मुमोच भूत्वा गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमराम्बलिं वै तं श्रोततालैरपसारयन्तं स्मरत्कजास्यं निजहृत्सरोजे विश्वेशमौलीस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करिणा हरं सलीलं पितरं स्वकीयम् पूजयन्हास्ति मुकः सपायात् स्तम्भी रमास्यं गुसृणाङ्गरागम् सिन्दूरपुरारुणकान्तकुम्भम् कुचन्दनाश्लिष्टकरं गणेशम् ध्यायेत्व चित्ते सकलेष्टदन्तम् स भीष्म जलं समाधय कुचौ स्वमातुः षडस्य पीतौ स्वार्धमुदेधेऽसौ कलभा ननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्याम् भक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचामृगाख्या सम्भोगलोलं मदविह्वलाङ्गम् विघ्नोगविद्वंसनसक्तमेकम् नमामि कान्तं द्विरदाननं तम् हेरम्बवुद्यत्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन्सुरान् सुरान् च सर्वांसु पातुरत्यासु सदा गजास्यः पायनोक्तानि सनिश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपो विरुग्रं मनसा स्मरामि क्रीडातटां ते विभास्ये। वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातम् विश्वेश्वरं वाग्विरविष्टवन्ति वाचां निमित्तं स्वनिमित्तमाद्यं पदं त्रिलोक्या मदतत् सर्वेश्च सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणोः परं रूपमसौ स ఇమాం స్తుతిం యః పఠతిహ భక్త్యా సమాహితా సమాహిత ప్రీతిరతీవ శుద్ధః సంసీవ్యతే చీందిరయాని తాం తం దారిధ్య సంగం సవిదారయేనః నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి ఆఫర్ ప్రొడక్ట్స్ కోసం క్రింద డిస్క్రిప్షన్లో ఇచ్చిన టెలిగ్రామ్ ని క్లిక్ చేయండి